अथ मूर्तिरहस्यम्। ऋषिरुवाच नन्दा भगवती नामया भविष्यति नन्दजा। स्तुता सा पूजिता भक्त्या वशीकुर्याज्जगत्त्रयम्। कनकोत्तमकान्तिः सा सुकान्ति कनकाम्बरा। देवी कनकवर्णाभा कनकोत्तमभूषणा। कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा। इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना। या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ। तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहम्। रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा। रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा। रक्ततीक्ष्णनखा रक्तदशना रक्तदंष्ट्रिका। पतिन्नारीवानुरक्ता देवी भक्तं भजेज्जनम्। वसुधेव विशाला सा सुमेरुयुगलस्तनी। दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ। कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि। भक्तान् सम्पादयेद्देवी सर्वकामदुघौ स्तनौ। खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा। आख्याता रक्तचामुण्डा देवी योगेश्वरीति च। अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम्। इमां यः पूजयेद्भक्त्या सव्याप्नोति सचराचरम्। अधीतेय इमं नित्यं रक्तदन्त्या वपुस्तवम्। तं सा परिचरेद्देवी पतिं प्रियमिवाङ्गना। शाकम्भरी नीलवर्णा नीलोत्पलविलोचना। गम्भीरनाभिस्त्रिवली विभूषिततनूदरी। सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी। मुष्टिं शिलीमुखा पूर्णं कमलं कमलालया। पुष्पपल्लवमूलादिफलाढ्यं शाकसञ्चयम्। काम्यानन्तरसैर्युक्तं शत्रुं मृत्युभयापहम्। कार्मुकं च स्फुरत्कान्ति बिभ्रति परमेश्वरी। शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता। विशोकादुष्टदमनी शमनी दुरितापदा। उमा गौरी सती चण्डी कालिका सा च पार्वती। शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् नमन्। अक्षय्यमश्नुते शीघ्रमन्नपानामृतं फलम्। भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा। विशाललोचना नारी वृत्तपीनपयोधरा। चन्द्रहासं च डमरुं शिरः पात्रं च बिभ्रति। एकवीरा कालरात्रिः सैवोक्ता कामदास्तुता। तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभृत्। चित्रानुलेपना देवी चित्राभरणभूषिता। चित्रभ्रमरपाणिः सा महामारीति गीयते। इत्येता मूर्तयो देव्यायाख्याता वसुधाधिपा। जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः। इदं रहस्यं परमं न वाच्यं कस्यचित्त्वया। व्याख्यानं दिव्यमूर्तीनामभीष्टफलदायकम्। तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरम्। सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्यासमैरपि। पाठमात्रेण मन्त्राणां मुच्यते सर्वकिल्बिषैः। देव्याख्यानं मयाख्यातं गुह्याद्गुह्यतरं महत्। तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम्। इति मूर्तिरहस्यम्। जगदम्बार्पणमस्तु। अथ क्षमापणास्तोत्रम्। अपराधसहस्राणि क्रियन्ते हर्निशं मया। दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनम्। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी। यत्पूजितं मया देवि परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरेत्। यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके। इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्यूनमधिकं कृतम् तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरी। कामेश्वरि जगन्मातः सच्चिदानन्दविग्रहे। गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपम्। सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। जगदम्बार्पणमस्तु। ॐ।